श्रीगणेशाय नमः अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य बुदकौषि ऋषिः श्रीसीतारामचन्द्रौ देवता अनुष्टुछन्द सीताशक्तिः श्रीमद् हनुमानकीलकम् श्रीरामचन्द्रप्रीत्यर्थे जपे विनियोगः अथ ध्यानं ध्यायेदाजारूपाहं व्रतशरधनुषं बद्धपद्मासनस्थं पीतं वासो नवकमलदल स्पर्धिनेत्रं प्रसन्नम् वामाङ्कारुडसीता नीरदाभं, नाना नानालङ्कारदीप्तं ददतमुरुजटामण्डनं रामचन्द्रम् इति ध्यानं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं एक पूसा महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटामुकुटमण्डितं सासीतुन्दनुर्बाणा पाणि नक्तं चरान्तकं स्वलीलया जगत् आविर्भूतं मजं विभु रामरक्षा पठे प्राज्ञा पापामि सर्वकामदां शिरो मे राघव पातु भालं दशरथात्मजा कौसल्येयोदृश पातु विश्वामित्रप्रियश्रुती घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सल जिह्वाविद्यानिधि पातु कण्ठं भरतवन्दित स्कन्धौ दिव्या आयुधपातु भुजो करौ सीतापती पातु हृदयं जामदज्ञजी मध्यं पातु खरद्वंसी नाभिं जाम्बवदाश्रय सुग्रीवेशकटी पातु शक्तिनि प्रभु। उरुरघुत्तमपातु रक्षकुलविनाशकृत जानुनीसेतुकृपातु जङ्घे दशमुखान्तकपादो विभीषणश्रीद पातु रामोऽखिलं बभू एतां रक्षां सुकृती पठे सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योमा चारिण छद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभि रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापै भुक्तिं मुक्तिं च विन्दति जगज्जैत्रेकमन्त्रेण रामनामभिरक्षितं यः कण्ठे धारये तस्य करस्था सर्वसिद्धय वज्रपञ्जरनामेदम् कवचं स्मरे अव्याहताम्य सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हर तथा लिखितवान् प्रात प्रबुद्धो बुधकौशिक आरामकल्पवृक्षानां विरामः सकलापदाम् अभिरामस्त्रीलोकानां राम श्रीमाणसनप्रभु तरुणोरूपसम्पन्नौ सुकुमारो महाबलो पुण्डरीकविशालाक्षौ क्षीरकृष्णाजिनाम्बरौ फलमूलशिणौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथ सेतौ भ्रातरो रामलक्ष्मणौ शरण्यो सर्वसत्त्वानां श्रेष्ठो सर्वधनुष्यमतां रक्षकुलनिहन्तारौ प्राये तां नो रघुत्तमो विषस्पृशा वक्षया शुभनिशसङ्गिनो रक्षणाय मम रामलक्ष्मणा अवघृत्पथि सदैव गच्छता सन्नद्धकवचीखङ्गी चापबाणधरो युवा गच्छन्मनोरथोऽस्माकं रामः पातु स लक्ष्मणो रामो दाशरथीशूरो लक्ष्मणा अनुचरो बली काकुत्सः पुरुषः पूर्णा कौसल्येयो रघुत्तमा वेदान्तवेद्यो यज्ञेश पुराणपुरुषोत्तमा जनकीवल्लभ श्रीमान् अप्रमेयपराक्रमा इत्येतानि जपे नित्यं मदभक्तश्रद्धयाम्बित अश्वमेधादिकं पुण्यं सम्प्राप्नोती न संशय रामं दुर्वातलश्यामम् पद्माक्षं पीतवाससं स्तुवन्तीनामभिदिव्ये न ते संसारिणो नर रामं लक्ष्मणं पूर्वजं रघुवरं सीतापतिं सुन्दरं काकुस्थं करुणार्णवं विप्रप्रियं धार्मिकम् राजेन्द्रं सत्यसन्दं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावनारीं रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः श्रीराम राम रघुनन्दनराम राम श्रीराम रामभरताग्रज राम राम श्रीराम रामरणकर्कश्य राम राम श्रीराम शरणं भव राम राम श्रीरामचन्द्रचरणो मनसा स्मरामि श्रीरामचन्द्रचरणो वचसा गृणामि श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्र स्वामी रामो मत्सखा रामचन्द्र सर्वस्वमी रामचन्द्रो दयालु नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मनो यस्य वामे तु जनकात्मजा पुरुतो मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथम् कारुण्यरूपं करुणाकरं तम् श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखा वन्दे वाल्मीकिकोकिलम् अपदामपहर्तारं दातारं सर्वसम्पदा लोकाभिरामं श्रीरामम् भूयो भूयो न माम्यहं भर्जनं भवबीजानाम् अर्जनं सुखसम्पदा तर्जनं यमदूतानां राम रामेति रामो राजमणि सदा विजयते रामं रमेशं भजे रामेनाभियतानिशाचर्चमो रामाय तस्मै नमः रामानस्ति परायणं परतरं रामस्य दासोऽस्म्यहम् रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर राम रामेति रामेति रमे रामे मनोरमे रामनाम राम वरानने इति श्रीबुधकौशिकविरचितं श्रीरामरक्षास्तोत्रं सम्पूर्णं श्रीसीतारामचन्द्रार्पणमस्तु